ओम श्री विष्णु सहस्रनाम स्तोत्रम। हरिः ओम। विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थाणुर्भूतादिर्निद्रव्ययः सम्भवो भावनो भर्ता प्रभुवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महासुनः अनाधिनिधनो धाता विधाता धातुरुत्तमाः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभोः विश्वकर्मा मनुत्वष्टस्तविष्टस्तवीरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः